रेकॉर्ड करोमि। सरि, किञ्चित् अग्रे पश्यामः। बुद्धिमती इति पदं दत्तं, प्रायः अस्य प्रयोगः सम्यक् एव कृतः, किन्तु केचन किं कृतवन्तः, वाक्ये बुद्धिमत्यौ अथवा बुद्धिमत्यः इति पदम् उपयुज्य वाक्यं रचितवन्तः। तर्हि अत्र कः दोषः आचरितः? वचनपरिवर्तनं कृत्वा पदस्य प्रयोगः कृतः, तद् न कर्तव्यम्। अहं मनसि किमपि विचिन्त्य एव बुद्धिमती इति पदं दत्तवान्, तर्हि तत्र वचनपरिवर्तनं न कर्तव्यम्। पुनः समीचीनम् इति पदम् अहं लिखितवान्, किन्तु केचन समीचीना इति स्त्रीलिङ्गं पदं लिखित्वा वाक्यरचनां कृतवन्तः, तदपि न इष्टं। समीचीनं नपुंसकलिङ्गं पदम् उपयुज्य वाक्यरचना कर्तव्या, नो चेत् सम्यक्। तर्हि संयोज्य प्रायः सर्वे अपि 5 अङ्कान् दत्तवन्तः। केवलं स्थलद्वये केषाञ्चन तत्र भ्रमः जातः। इदानीं पिबन्तः इत्यत्र साधु उत्तरम् अस्ति शत्रुप्रत्ययः, किन्तु तत्र भ्रमवशात् केचन कर्मणि लट्लकारः इति सूचितवन्तः। एतद् अनुचितम्, एतदेव समीचीनम्। नो चेत् अत्र क्लेशः न अनुभूतः प्रायः भवद्भिः। प्रश्नः कोऽपि अस्ति वा अत्र? अस्तु, अग्रे गच्छामि। अत्र पदच्छेदं कुरु इति उक्तवान्। पदच्छेदं कुरु नाम प्रायः अत्र इदानीम् अत्र अस्य चिह्नस्य नाम किम्? उच्यताम्। नाम किम्? बिन्दु, बिन्दुः अत्र अस्ति किल, अस्य नाम किं संस्कृते? अनुस्वार। अनुस्वारः इति उच्यते। अनुस्वारः। पदच्छेदं कुर्मः, तदा अनुस्वारस्य स्थाने अस्माभिः लेखनीयम्, मकारः लेखनीयः। कार्याणाम् इति अनुस्वारस्य स्थाने मकारः लेखनीयः। पारम् इत्यत्र पारम्। अत्र यो इति अस्ति, किन्तु तत्र मूलरूपं किं? यः। पुनः अत्र स इत्येव अस्ति, मूलरूपम् अस्माभिः ज्ञायते, सः। अत्र यः सः इति। नो चेत् अन्यत्र कुत्रचित् अपि अत्र पदच्छेदस्य अवकाशः नास्ति। अन्वयं लिख, अत्रापि प्रायः सर्वे सम्यक् कृतवन्तः। इदानीम् अन्वयलेखनसमये किं किं न कर्तव्यम् इति वदामि। किं किं न कर्तव्यम्? नूतनपदस्य योजनम्, नूतनपदस्य योजनम्, नूतनपदस्य योजनं न कर्तव्यं। यदि क्रियते चेदपि तत् केवलम् अध्याहारः इति साधयितुम्। अध्याहारः इत्यत्र क्रियापदं किमपि न दृश्यते, तदर्थं मात्रं कर्तुं शक्यते। तद्विहाय अहम् इच्छामि इतोपि पदद्वयं भवतु इति कल्पनां कृत्वा नूतनानि पदानि न योजनीयानि। यत्र अत्यावश्यकमस्ति एव, अत्र अस्य अन्वयकरणे नूतनस्य पदस्य आवश्यकता एव नास्ति। यः कर्मणा कार्याणां पारं गच्छति स बुद्धिमान्। अत्र अध्याहारस्य अपि अपेक्षा नास्ति। पुनश्च यदि कुत्रचित् समस्तं पदम् अस्ति चेत्, समस्तं पदम् उदाहरणं ददामि। इदानीं दशरथपुत्रः इति एकं समस्तं पदम् एतदुच्यते, दशरथपुत्रः। किन्तु अन्वयलेखनसमये एवं न लेखनीयम्।
रथस्य पुत्रः इति न लेखनीयम्। यथा समस्तपदम् उपयुक्तम् अस्ति मूलवाक्ये तथैव अन्वये अपि समानं समस्तपदं लेखनीयम्। अस्तु, तदनन्तरं तात्पर्यं विवृणु। केचन आङ्ग्लभाषया वा कन्नडभाषया वा लिखितवन्तः, प्रायः तत्र मम दोषः, मया वक्तव्यमासीत् अत्र कया भाषया तात्पर्यं लेखनीयम् इति, तद् प्रायः मम दोषः एव। परीक्षा दृष्ट्या तु कन्नडया वा आङ्ग्लभाषया वा भवन्तः लेखितुम् अर्हन्ति। अत्र भवताम् अभ्यासः भवतु इति अहम् इच्छामि यत् संस्कृतेन एव लिखन्तु इति। संस्कृतचिन्तनस्य अभ्यासः भवति, संस्कृते लेखनस्यापि अभ्यासः भवति। तर्हि अस्मिन् प्रश्ने कोऽपि संशयः, किमपि अन्यत् प्रष्टव्यं वा? महोदय, अन्वय ಏನ್ ಬರಿಬೇಕು ಹೇಳಿ ಮहोदय? अन्वय तदेव वर्णपरिवर्तनं कृत्वा संख्यानि स्थापयामि, संख्याः स्थापयामि। अस्तु, तर्हि यः इति प्रथमं पदं, यः कर्मणा कार्याणां पारं गच्छति सः बुद्धिमान्। प्रायः अत्र अध्याहारः शक्यते, सः बुद्धिमान् अस्ति अथवा भवति इति अष्टमं पदं योजयितुं शक्यते। बुद्धिमान् भवति अथवा अस्ति इति अष्टमं पदं। पुनरेकवारं वदामि, अन्वयः नाम किं? वाक्यरूपं नाम किं? यत्र आदौ कर्तृपदं, तदनन्तरं कर्मपदम्, अन्ते क्रियापदम्। अत्र क्रियापदम् अन्ते नास्ति, कुत्रचित् मध्ये अस्ति। पुनश्च आदौ कर्तृपदं नास्ति, कर्तृपदम् अत्रापि कर्तृपदमपि मध्ये अस्ति। तर्हि आदौ कर्तृपदं, यः कर्मणा कार्याणां पारं गच्छति सः बुद्धिमान् अस्ति इत्येवम् अन्वयः इति उच्यते अस्य वाक्यस्य। सत्यप्रेमा भगिनी, स्पष्टं वा? स्पष्टं महोदय, स्पष्टम्। अस्तु, तर्हि अग्रे गच्छामि। महोदय, अत्र किञ्चित् संशयः अस्ति। पृच्छतु भगिनी। कार्याणां कर्मणा अत्र किमर्थं कार्याणां तृतीये स्थाने आगच्छति, किन्तु कर्मणा द्वितीये स्थाने? भवती वदतु तत्र। अस्तु, भवती इदानीं संख्यां वदतु, अहम् अन्येन वर्णेन लिखामि, तस्य परिशीलनं कुर्मः। तत्र आदौ किं भवेत्? यः इत्येव आदौ वा? आम्। द्वितीयं अहं पृच्छामि, द्वितीयं किमर्थं कर्मणा अस्ति, कार्याणां नास्ति? यदि कार्याणाम् अस्ति तर्हि तृतीयं किं भवेत्? कर्मणा। यदि कार्याणां लिखति चेत् तृतीयं पारं भवेत्। अस्तु। तदनन्तरं करणं। यतोहि पारं कस्य पारम् अथवा केषां पारं? पारम् इत्युक्ते ऑन द अदर साइड, क्रॉस ओवर इति। केषां पारं? कार्याणां पारं। यः कार्याणां पारं कर्मणा गच्छति सः बुद्धिमान् इति वा लेखनीयं। किन्तु अस्य अपेक्षया पूर्वतमः क्रमः एव बोधम् इतोपि असन्दिग्धतया जनयति, संशयं विना जनयति। इदानीं यः इति कश्चन जनः, कर्मणा इत्युक्ते तेन क्रियमाणेन कर्मणा, क्रियाभिः इति। किं साधनीयं? कार्याणां पारं सः गच्छेत् इति। यः गच्छति सः बुद्धिमान् भवति इति। तत् किञ्चित् अभ्यासेन अत्र हरितवर्णेन लिखितः क्रमः उचितः वा, नीलवर्णेन लिखितः क्रमः उचितः वा इति अभ्यासेन भवति। प्रायः अन्वयविषये कदाचित् मम अपि दोषः भवति, अहमपि अभ्यासं कुर्वन्नेव अस्मि, किन्तु
अभ्यासेन तत्र अस्माकम् अस्तु एवं स्पष्टं भवति ये पठन्ति तेषां कृते इति बोधः भवति। अस्तु, अहं कार्याणामेव द्वितीयं पदं लेखितुम् इच्छामि चेत् तर्हि तृतीयं पदं पारं भवेत्, तदनन्तरं कर्मणा इति उच्यते। अस्तु। अस्मिन् भागे अत्र भवन्तः एतद् प्रश्नं पठित्वा भवान् किञ्चित् अभवत् वा, कथं लेखनीयं, किं चिन्तनीयम् इति? प्रश्नः स्पष्टः आसीत् वा? संशयः आगतः वा? प्रश्ने स्पष्टता आसीत् वा अत्र किं कर्तव्यम् इति? स्पष्टमस्ति। स्पष्टम् आसीत्। तत्र किन्तु सरलं नास्ति, यतोहि संवादः अपि चिन्तनीयः। उभयोः जनयोः मध्ये कश्चन संवादः चिन्तनीयः। पुनः संवादे एतानि पदानि योजनीयानि, अतः कार्यद्वयम् अस्ति। पुनश्च यः संवादः अत्र रच्यते सः संवादः अर्थयुक्तः भवेत्। एवमेव 10 वाक्यानि लिख्यन्ते चेत् अस्तु, वाक्यानि शुद्धानि, किन्तु परस्परं वाक्यानां परस्परं सम्बन्धः न भवति। अतः एतत् अयं प्रश्नः कठिनः एव। संवादः रचनीयः, दत्तानि पदानि प्रयोक्तव्यानि इति अंशद्वयम् अत्र अस्ति। पुनः किमर्थम् एतद् कार्यं दत्तम् इत्युक्ते सम्भाषणस्य अभ्यासः भवतु इति। रमेशः किं वदति, गोपालः किं वदति इति। पुनः अत्र किं परीक्षितं विना, तर्हि अत्र का विभक्तिः प्रयोक्तव्या? द्वितीया अथवा तृतीया अथवा पंचमी। रोचते इत्यत्र का विभक्तिः प्रयोक्तव्या? प्रथमा विभक्ति। चतुर्थी विभक्ति। चतुर्थी। पुनः एकवारं स्पष्टीकरोमि। इदानीं मधुरं नाम किमपि स्वीट् अस्ति। मधुरं रोचते, मधुरम् इति प्रथमा विभक्तिः एव भवेत्। किन्तु कस्य कृते मधुरं रोचते? इदानीम् एवमेव वदामि, सुन्दरस्य कृते अथवा किशोरस्य कृते। तर्हि अत्र किशोराय इति अत्र चतुर्थी विभक्तिः भवेत्। यः पदार्थः इष्टतां जनयति, मधुरम् इति कश्चन पदार्थः, एषः पदार्थः इष्टतां जनयति, इच्छां जनयति। यः पदार्थः इच्छां जनयति सः पदार्थः प्रथमा विभक्तौ भवेत्, मधुरम्। अत्र प्रसंगे मधुरम्। पुनश्च कस्मिन् जने इच्छां जनयति, सः जनः चतुर्थ्या विभक्त्या लेखनीयः, इत्युक्ते किशोराय। तर्हि मधुरम् इति पदार्थः किशोराख्ये जने इच्छां जनयति। रोचते इत्यस्य अर्थः अस्ति इच्छां जनयति। इच्छां जनयति। लाइक इति क्रियापदर्थः क्रिएट्स लाइक। हू क्रिएट्स लाइक? मधुरम क्रिएट्स लाइक। अतः मधुरमेव कर्तृपदं, कर्ता मधुरम अस्ति। मधुरम इज द वन हू इज जनरेटिंग। ಆಸೆಯನ್ನು ಹುಟ್ಟಿಸುತ್ತೆ ಯಾವುದು? ಮಧುರ ಅನ್ನೋ ಪದಾರ್ಥ. ಯಾರಲ್ಲಿ ಆಸೆಯನ್ನು ಹುಟ್ಟಿಸುತ್ತೆ ಅಂದ್ರೆ ಕಿಶೋರನಿಗೆ ಈ ಮಧುರ ಅನ್ನೋ ಪದಾರ್ಥ ಆಸೆಯನ್ನು ಹುಟ್ಟಿಸುತ್ತೆ ಅಂತ ನನ್ನ ದುಷ್ಟ ಕನ್ನಡ ಭಾಷೆಯ ಕಿಂಚಿತ್ ವದಾಮಿ. किन्तु अत्र कर्तृपदं कर्ता अस्ति मधुरम। रोचते इत्यस्य अर्थः लाइक इति नास्ति, नॉट इक्वल टू लाइक। रोचते इत्यस्य अर्थः इच्छां जनयति इति। मधुरं रोचते।
मधुरम् इच्छां जनयति कस्मै किशोराय अतः अत्र चतुर्थी विभक्तिः रोचते इति धातुपदस्य प्रयोगे चतुर्थी विभक्तिः प्रयोगे नमः इत्यत्र तृतीया विभक्तिः परितः Is it desire, sir? किं किं रोचते इति वा क्रिएट्स लाइक और क्रिएट्स डिजायर इति डिजायर उत्पादयति Creates. Okay. क्रिएट्स अस्य वाक्यस्य इंग्लिश ट्रांसलेशन इज नॉट दैट किशोर लाइक्स स्वीट रॉन्ग ट्रांसलेशन स्वीट क्रिएट्स अ सेंस ऑफ डिजायर इन किशोर ನನಗಿದು ಬೇಕು ಅಂತ उत्पादनं करोति उत्पादनं करोति इदानीम् अहम् आपणं गच्छामि तत्र बहूनि मधुराणि सम्यक् स्थापितानि सन्ति तर्हि प्रति मधुरं किं वदति आगच्छतु अत्र मां खादतु अत्र आगच्छतु मम क्रयणं करोतु इति अस्मासु तानि मधुराणि आशां जनयन्ति तदर्थं रोचते इति धातुः अस्ति रुचिम् उत्पादयति रुचिः इति पदं श्रुतं किल रुचिः रुचिम् उत्पादयति रुचिं जनयति तदनन्तरं किशोरः मधुरस्य क्रयणं करोति तदनन्तरं मधुरस्य खादनं करोति आदौ रुच्युत्पादनं भवति रुचेः उत्पादनं तद् मधुरं करोति परितः इति पदस्य योगे का विभक्तिः द्वितीया वा षष्ठी वा अव्ययम् इति त्वं अव्ययमेव अस्ति किन्तु यदा एतद् अव्ययम् अस्ति समीपे कस्य पदस्य कस्याः विभक्तेः प्रयोगः कर्तव्यः यद् नमः इति तृतीया रमाय महाय महा इति तृतीया विभक्तिः परितः इति पदस्य प्रयोगे द्वितीया षष्ठी नैव तृतीया गणद्वयम् अस्ति षष्ठी विभक्तिः इति इदानीम् अत्र पुरतः षष्ठीकोटौ भवति पुरतः पृष्ठतः वामतः दक्षिणतः किन्तु परितः अपरं पदं किम् उभयतः अभितः उभयतः इत्यस्य अत्रैव द्वितीय विभक्ति परितः उभयतः ಎರಡು ಕಡೆ उभयतः इत्यत्र मम संशयः अस्ति अतः अहं कोशम् एकवारं द्रष्टुम् इच्छामि उभयतः अत्र किं कारकम् पुनाति उभयतः पुरुषान् उभयते एकविंशतिम् उभयतः कृष्णम् विभक्तिः एव सम्यक् अत्र उदाहरणं निरूपितम् अस्ति कृष्णम् उभयतः गोपाः इति लघुवाक्यम् अत्र दृश्यते कृष्णम् उभयः उभयः अपि द्वितीया विभक्तेः कोटौ भवति उभयः किन्तु अव्यये एतेषां पदानां परिवर्तनं न कर्तव्यं परितेः परितस्य इति न परितः इत्येव कर्तव्यम् अस्तु सः तृतीय विभक्ति क्रुध्यति चतुर्थी विभक्ति चतुर्थी विभक्ति दोषद्वयं कम् अत्र कथं रेप उकारः अस्ति किन्तु समये
ऋकारयोजितः दोषः कृ इत्येव उचितं कृ एतदेव समीचीनं ऋकारः न योजनीयः रकारः पुनश्च उकारः क्रुध्यति यं प्रति कोपः अस्ति यं अर्थं का महोदय क्रुध्यति ಅಂದ್ರೆ ಕೋಪ ಮಾಡ್ಕೊಳ್ಳೋದು एकं लघुवाक्यं लिखामि जनकः अत्र पुत्रः लिखामि अत्र पुत्रशब्दः कस्यां विभक्ति चतुर्थी विभक्ति किं रूपं किं रूपं भवतु पुत्राय पुत्राय ಅಂದ್ರೆ ಸತ್ಯಪ್ರೇಮ ಭಗಿನಿ ಜನಕ ಪುತ್ರಂ ಪ್ರತಿ ಕೋಪಂ ಕರೋತಿ ಇತಿ ಅರ್ಥಃ ತಂದೆ ಮಗನ ಮೇಲೆ ಕೋಪ ಮಾಡ್ಕೊಳ್ತಾ ಇದ್ದಾರೆ ಜನಕಃ ಪುತ್ರಾಯ ಕ್ರುದ್ಧಿ ಸಂಸ್ಕೃತ ಭಾಷಾಯಾಂ ಏವಂ ಲೇಖನೀಯಂ ಯಾರ ಮೇಲೆ ಕೋಪ ಇದೆಯೋ ಆ ಒಂದು ಪದ ಚತುರ್ಥಿ ವಿಭಕ್ತಿಯಲ್ಲಿ ಇರಬೇಕು ಸ್ಪಷ್ಟವಾ नत्वा इदं पातुं सरलं गन्तुं सरलं प्रपठ्य इत्यपि सरलम् अत्र दर्शयितुम् इच्छामि कस्य दर्शयितुम् इच्छामि इत्युक्ते कस्य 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 टेस्ट 2 46 केन प्राप्तं राधिका भगिन्याः वाक्यानि वारं दर्शयितुम् इच्छामि सम्यक् भगिनी एव पठतु राधिका भगिनी भवती अस्ति वा महोदय भवती पठतु वाक्यानि भवत्याः एव पत्रम् इदं रमेशः गोपाल त्वं मन्दिरम् इच्छसि वा गोपालः आम् त्वया सह गन्तुम् इच्छामि रमेशः देवं विना वयं न जीवाम ಅದು ಜೀವಾಮಹ ಆಗ್ಬೇಕಿತ್ತ ಮಹೋದಯ देवं विना न जीवामः तत्र भवती किं लकारम् इष्टवती लोट् लकारं वा लोट् लकार तत्र प्रश्नः क्रियते वा नो चेत् वाक्यम् उच्यते वा इदानीम् अहम् आङ्ग्लभाषा वदामि गोपालः आम् देवरु नानु आङ्ग्लभाषया वदामि लेट् अस् नाट् लिव् वितौट् गाड् यदि लोट् लकारः उच्यते चेत् अनुवादः एवं भवति लेट् अस् नाट् वितौट् गाड् इति केनापि कन्नडया वक्तुं शक्यते वा लेट् अस् नाट् लिव् वितौट् गाड् कृपया कोऽपि वदति वा ಗೊತ್ತಾಗಲಿಲ್ಲ ಮೇಡಮ್ ದೇವರಿಲ್ಲದೆ ಬದುಕುವುದು ಬೇಡ without God let us not live without God देवं विना न जीवामः भगिनी मम आङ्ग्लभाषया यद् वाक्यं मया अधुना उक्तं तद्वाक्यमेव कन्नडभाषया वदतु ದೇವರಿಲ್ಲದೆ ನಾವು ಜೀವಿಸಲು ಸಾಧ್ಯವಿಲ್ಲ ಅದರ್ಥ ಬರಲ್ಲ ಇನ್ನೊಂದ್ಸರಿ ಹೇಳಿ ಮಹೋದಯ ಲೆಟ್ಸ್ ನಾಟ್ ಲಿವ್ ವಿತೌಟ್ ಗಾಡ್ ದೇವರಿಲ್ಲದೆ ಇರುವುದು ಬೇಡ ದೇವರಿಲ್ಲದೆ ಇರುವುದು ಬೇಡ ಅಂತ ಬರುತ್ತೆ ನಾವು ಇರುವುದು ಬೇಡ
इतरः यदि लट् अस्ति चेत् अतः विसर्गैव लट्लकारस्य रूपं साधितम् ದೇವರಿಗೆ ನಾವು ಜೀವಿಸಲ್ ನಮಗೆ ಜೀವನ ಮಾಡಕ್ಕಾಗಲ್ಲ ಅಂತ. Sir, voice is not clear. हरि ओम श्रूयते वा? Now it is clear, sir, but earlier Okay, it was not that much clear. I'll switch off my video to save bandwidth. Yeah. ರಾಧಿಕಾ ಭಗಿನಿ, ಇದಾನಿಂ ಅರ್ಥವಗತಃ ವಾ? ದೇವರಿಲ್ಲದೆ ನಾವು ಜೀವನ ಮಾಡುವುದು ಬೇಡ इति अर्थः भवति यदि विसर्गं न स्थापयामः। विसर्गं स्थाप्यते चेत् लट्लकारः जीवामः इति लट्लकारः। अर्थः किं सिद्ध्यति? देवरिಲ್ಲದೆ ನಮಗೆ ಜೀವನ ಮಾಡಕ್ಕಾಗಲ್ಲ। गोपालः आम् मंदिरे लक्ष्मीं नत्वा प्रसादं स्वीकरोमि। रमेशः लक्ष्म्यै नमः। अत्र यकारः योजनीयः, मया न दृष्टः। लक्ष्म्यै लक्ष्म्यै इति। हाँ महोदय। अग्रे गोपालः रमेश मंदिरं परितः उद्यानम् अस्ति। रमेशः उद्यानं मह्यं बहु रोचते। गोपालः अहं मंदिरे श्लोकं प्रापठ्य उद्यानं गच्छामि। पठ्य प्राप्य पठ्य प्रापठ्य प्रापठ्य पठ्य आकारस्तु प्रा इति न प्र इत्येव किल। प्रापठ्य उद्यानं गच्छामि। रमेशः शीघ्रं गच्छामः। चालकः तुभ्यं ಅದು ಕೂಂತೇಲಿ ಆಗಿದೆ ಮಹೋದಯ, ಅದು ಕೃಂತೇಲಿ ಗೊತ್ತೇ ಆಗ್ಲಿಲ್ಲ ಮೇಡಮ್ ಮಹೋದಯ। ಕೃದ್ಯತಿ ವಾ ಅತ್ರ ಅಂಡರ್ಲೈನ್ ಕೃತವಾನ್ इति। कೃದ್ಯತಿ वा गोपालः न चालकः मह्यं न कृद्यति। चालकः उत्तमः जनः अस्ति। तत्र अस्ति वाक्यां मितः सम्बन्धः अपि अस्ति। सर्वाणि पदानि उपयुक्तानि। मम ध्वनिः सम्यक् श्रूयते वा अधुना? पुनः कहते वा? Not very clear. ಶೇಕ್ ಆಗ್ತಾ ಇದೆ ಬರ್ತಾ ಇದೆಯಾ? ಸಾರಿ ನಾನು ಇವತ್ತು ಎಲ್ಲರೂ ಇಂಟರ್ನೆಟ್ಸ್ ಮಾಡ್ತಿದ್ದಾರೆ, ಅದಕ್ಕೋಸ್ಕರ ಎಕೋ ಬರ್ತಾ ಇದೆ। ನಮಸ್ಕಾರ. ಈಗ ಸ್ವಲ್ಪ ಬೆಟರಾ? ಮಹೋದಯ ಕೇಳಿಸ್ತಾ ಇದೆ। Yes. अस्ति वा अधुना? अधुना Sorry. अस्ति। इदानीम् अग्रे एतेषां प्रश्नाः सर्वे एव लिखितवन्तः। चर्चां कर्तुं अत्र किञ्चित् एकनिमिषम् आगच्छामि स्वीकृत्य। अत्र विशेषणभावः आदौ तावत् विशेष्यं के विशेष
विशेषणं सः श्लोकः यद्वचनं विभक्तिः ओ सः विशेषणं किम् एकं सरलम् उदाहरणं कुतः महाराज हर्षिं द्रष्टुं सः इति पदस्य इत्येव अर्थः किमर्थं तस्मात् कारणात् फॉर व्हाट तस्मात् कारणात् अलर्ट मी यदा ध्वनि श्रूयते क्राक् भवति वा ध्वनि आं महोदय आं महोदय द्वयमेव अस्ति पुनः स्थानपरिवर्तनम् आयाति वा गत्वा उपविशामि अधुना कथम् अस्ति क्लियर clearer It's clear. becomes bad immediately tell me I'm trying my No, best. sir, it is, even now it is, the voice is not clear, sir. For to others also please tell. It is breaking voice. Sir. it's breaking. अहमस्मि वा अत्र is it now of you please tell me is it better voice is better now No, sir. No, not yet. अधुना हरि ओम पूर्ववत् एव अस्ति वा is it like before Yeah. महोदय This is, महोदय bit better. उत्तमं किञ्चित् सम्यक् अस्ति वा किञ्चित् सम्यक् अस्ति. सम्यक् करोमि I'll continue and in case again what's the solution but tell me as soon as any there tell me Again, Again, it is done. continuing, sir. किञ्चित् कालं पश्यामः कथञ्चित् पत्रं समाप्य अत्र अन्तिमः तत् कथां
भवन्तः कथां श्रुतवन्तः तदर्थं प्रश्नः अत्र योजितः। बिहेवियर टुवर्ड्स राइट और प्रश्नः कैश्चित् वाक्यं निरूपय आसीत्। ओके, most of you have written well. Yeah, to this dvitiya pari Mahodaya, again your voice is breaking. I'm extreme अद्य अस्ति गृहे क्लेशः जायमानः अस्ति। श्रूयते वा? आं I can महोदय। hear you, but here and there it starts breaking. There it starts breaking, correct? What we'll do is I more, but quality because of internet. So I'll pause. Bhagini, you have Nagaratna Bhagini recording. Mahodaya. Here Sorry? today to be post. I convert. You will have recording. Okay. Dots you will see somewhere. Click on the 3. Stop recording or something. Mahodaya, I'm not the host, so Don't worry, it's okay. Don't. So I will here. I'm sorry. Take one session during. I'll ask you all class for today's law. If it is convenient to you all, extra class. Up here with Shanti Mantra. Arrangements for internet. We don't face the same situation. Shanti Mantram. Sarve bhavanah sarve niramaya bhadrani ma kaschit bhavet shanti shanti. अभ्यासकार्यं यद् लिखित्वा सूचयिष्यामि। भवन्तः किञ्चित् अभ्यास मित्राणि। పీఠం అనేటటువంటి పేరు. కాబట్టి ఇటువంటి పీఠంలో ఆరంభం నుంచి కూడా ప్రాచీనమైన గురు కొనసాగుతూ ఉన్నది. అటువంటి ఆ గురు పరంపరలో 36 అధిపతులు పరమ పూజ్యులైన గురువరేణ్యులు జగద్గురు శాంతితీర్థ మహాస్వామి వారు 13 సంవత్సరాలకు తమ యొక్క ఈ భారతదేశ యాత్రా సందర్భంలో भगिनी यस नागरत Mahodaya.
Should we end the call? ನಿಮಗೆ ಹೇಳಿರ್ಬೋದು ಭಗಿನಿ ನಾಗರತ್ನ ಎಂಡ್ ಮಾಡಿ ಅಂತ. Okay, I'll end the meeting. Okay.